श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ अष्टमोऽध्यायः अक्षरब्रह्मयोगः अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मम् किम् कर्मपुरुषोत्तमा अधिभूतम् च किम् प्रोक्तम् अधितैवम् किमुच्यते यज्ञकथम् गोत्रा देहेऽस्मिन् मधुसूदना प्रयाणकाले च कथम् ज्ञेयोत्मभिः श्रीभगवानुवाच अक्षरम् ब्रह्म परमम् स्वभावो जात्ममुच्यते भूतभावोद्भवकरः विसर्गः कर्म भूतं क्षरो भावः पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वरा अन्धकाले च मामेव स्मरन् मुक्त्वा कलेवरम् यत् प्रयाति समद्भावम् याति संशयः वापि स्मरन् भावम् कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिः मामेवैश्यस्य संशयम् अभ्यासयोगयुक्तेन ना। चेतसा नान्यकामिना त्या प्राणमावेश्य सम्यक् सतं परमपुरुषमुपैति दिव्यम् अक्षरं वेदविदो वदन्ति विशन्ति अर्जतयोगीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं सङ्ग्रहेण प्रवश्ये सर्वद्वाराणि मनोरुधिरुद्य चाधायात्मनः प्राणम् आस्थितो योगधारणा ओमित्तेकाक्षरं ब्रह्मा व्याहरन् मामनुस्मरन् व्या य प्रयाति जलन् देहम् सयाति परमाङ्गलिम् अधन्यचेता पाठा नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्मा दुःखालयमशाश्वतम नाप्नुवन्ति महात्मानः संसिद्धिम परमां गताः आब्रह्मभुवनां लोகாः पुनरावृत्तिं नोजजुना मामुपेत्य कౌन्तेया पुनर्जन्मनविद्यते सहस्रयुग पर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिम् युगसहस्रान्ताम् सहस्रान्ताम् देवो रात्रविदो जनाः अव्यक्ता जलयासराः प्रभवन्त्यः प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूत्वा भूत्वा प्रलीयते रात्यागमेव शप्पार्था न भवत्यह रागमे परस्तस्मात्तु भावोऽन्यो सनातनः न विनश्यति अव्यक्तोऽक्षर प्रयातायान्वितं कालं वक्ष्यामि भरतर्षभाज्योतिरः शुक्लः धीमते एकया यात्यनावृत्तिम् अन्यया वर्धते पुनः नैके सुखिवातजानन् योगी मुह्यति कश्चन तस्मा सर्वेषु कालेषु योगयुक्तो भवार्जुना वेदेषु यज्ञेषु तपःसु चैव दानेषु यत्पुनः योगी श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोः